मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि ब्रजेन्द्रभानुनन्दनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरीवितानमण्डपे प्रबालज्वालपल्लव प्रभारुणाङ्घ्रिकोमले वराभया स्फुत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गला प्रसङ्गभङ्गुभ्रुवां सुविभ्रमं ससम्भ्रमं दिगन्तवानपातने निरन्तरं वशीकृता प्रतीतनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। तरित्सुवर्णचम्पका प्रदीप्तगौरविग्रहे मुखप्रभाप्रास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चकोरसामलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराजकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशेषहावभावधीरहीरहारभूषिते प्रभूतसातकुम्भकुम्भकुम्भिकुम्भसुस्तनि प्रशस्तमन्दहास्याचूर्णपूर्णसौक्षसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मृणालबालवल्लरीतरङ्गरङ्गदौलते लताग्रलास्यलोलनीललोचनावलोकने ललूलन्मिलन्मनोज्ञमुग्धमोहनासरे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। सुवर्णमालिकाञ्चिते त्रिरेखकम्बुकण्ठगे त्रिशूलमङ्गलीगुन्त्रिरत्नदीप्तिदीधिति सलोलनीलकुन्तले प्रसन्नगुच्छगुम्फते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। नितम्बबिम्बलम्बमानपुष्पमेखलागुन् प्रशस्तरत्नकिङ्कणीकलापमध्यमञ्जुले करिन्दसुन्दरदण्डिकावरोहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनेकमन्त्रनादमञ्जुनुपुरारवस्खलत्समाजराजहंसवंशनिक्वनानि गौरवे विलोलहेमवल्लरीविडिम्बचारुचङ्क्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनन्तकोटिविष्णुलोकनम्रपदं जार्जिते हिमाद्रिजा पुलोमजा विरिञ्चिजावरप्रदे अपारसिद्धिवृद्धिदिग्धसप्तदाङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतेश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमस्तुते। इतीदमातभुस्त्वं निशम्य भानुनन्दनी करोति सन्ततं जनं कृपाकटाक्षभाजनम्। भवेत्तदैव सञ्चिता त्रिरूपकर्मनाशनं लभेत ता ब्रजेन्द्रसूनुमण्डलं प्रवेशनम्।